तीनोत्तुङ्गपयोधराः परिलसत्सम्पूर्णचन्द्राननाः रत्नस्वर्णविनिर्मिताः परिलसत्सूक्ष्माम्बरप्रावृताः हेमस्नानघटीस्तथा मृदुपटीः उद्वर्तनं कौसुमं तैलं कङ्कतिकाङ्करेषु दधतीः वन्देऽम्बते दासिकाः तत्र स्फाटिकपीठमेत्य शनकैः उत्तारितालङ्कृतिः नीचैरुज्झितकञ्चुकोपरिहिता रक्तोत्तरीयाम्बरा वेणीबन्धमपास्य कङ्कतिकया केशप्रसादं मनाक् कुर्वाणा परदेवता भगवती चित्ते मम द्योतता अभ्यङ्गं गिरिजे गृहाण मृदुना तैलेन सम्पादितं काश्मीरैरगरुद्रवैर्मलयजैः उद्वर्तनं कारय गीते किन्नरकामिनीभिरभितो वाद्ये मुदा वादिते नृत्यन्तीमिह पश्य देवि पुरतः दिव्याङ्गनामण्डलीम् कृतपरिकरबन्धाः तुङ्गपीनस्तनाढ्याः मणिनिवहनिबद्धाः हेमकुम्भीर्दधानाः सुरभिसलिलनिर्यद्गन्धलुब्धालिमालाः सविनयमुपतस्थुः सर्वतः स्नानदास्यः उद्गन्धैरगरुद्रवैः सुरभिणा कस्तूरिकावारिणा स्फूर्जत्सौरभयक्षकर्दमजलैः काश्मीरनीरैरपि पुष्पाम्भोभिरशेषतीर्थसलिलैः कर्पूरपाथोभरैः स्नानन्ते परिकल्पयामि गिरिजे भक्त्या तदङ्गीकुरु प्रत्यङ्गं परिमार्जयामि शुचिना वस्त्रेण सम्प्रोञ्छनं कुर्वे केशकलापमायततरं धूपोत्तमैर्धूपितम् आलीवृन्दविनिर्मितां यवनिकामास्थाप्य रत्नप्रभं भक्तत्राणपरे महेश गृहिणी स्नानाम्बरम् उच्यताम् पीतन्ते परिकल्पयामि निबिडं चण्डातकञ्चण्डिके सूक्ष्मं स्निग्धमुरीकुरुष्व वसनम् सिन्दूरपूरप्रभम् मुक्तारत्नविचित्रहेमरचना चारुप्रभाभास्वरन् नीलं कञ्चुकमर्पयामि गिरिशप्राणप्रिये सुन्दरी विलुलितचिकुरेण छादितां सप्रदेशे मणिनिकरविराजत्पादुकान्यस्तपादे सुललितमवलम्ब्य द्राक्सखीमंसदेशे गिरिशगृहिणी भूषामण्डपाय प्रयाहि लसत्कनककुट्टिमस्फुरदमन्दमुक्तावली समुल्लसितकान्तिभिः कलितशक्रचापव्रजे महाभरणमण्डपे निहितहेमसिंहासनं सखीजनसमावृतं समधितिष्ठकात्यायनी स्निग्धं कङ्कतिकामुखेन शनकैः संशोध्यकेशोत्करम्
सीमन्तं विरचय्य चारु विमलं सिन्दूररेखान्वितं मुक्ताभिर्ग्रथितालकां मणिचितैः सौवर्णसूत्रैस्फुटं प्रान्ते मौक्तिकगुच्छकोपलतिकां ग्रथ्नामि वेणीमिमा।